अथ श्री पूर्णिमा महाशक्ति स्तोत्रम्। शिवस्य शिरसे चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीं एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसे चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीं एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं
चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीम् एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत्
निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीम् एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमापर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीम् एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे
नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीम् एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीम् एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत्
सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते। चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे। नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने। पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि। पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा। शशिनं च शिवं लक्ष्मीम् एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते। कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं। चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं। जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे। स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः। शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं। शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे। पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत्। शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं। लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते। चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे। नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने। पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि। पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा। शशिनं च शिवं लक्ष्मीम् एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते। कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं। चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं। जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे। स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः। शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं। शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे।
पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीं एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः शिवस्य शिरसि चन्द्रं वन्दे पूर्णप्रकाशकं यस्य ज्योत्स्नामयं रूपं पापहं सुखवर्धनं शिवचन्द्रकलाधारं गौरीप्रियं करालयं सर्वदुःखविनाशाय नमोऽस्तु तेजसां निधे पूर्णिमायां प्रबुद्धं यं शान्तिदं सौम्यविग्रहं सोमं सोमेश्वरं देवं नमामि भावरोगहृत् शशाङ्ककान्तिं सम्पूर्णं चित्तशुद्धिप्रदं परं ध्यायामि देवदेवं तं जगदाकारविग्रहं लक्ष्म्याः सहचरो देवो दिव्यसौम्यस्वरूपधृत् सर्वकामफलप्रदः भक्तानां सिद्धिकारकः पूर्णचन्द्रसमं रूपं श्रियमङ्गलदायकं दृष्टमात्रेण येनैव भवबन्धो विमुच्यते चन्द्रार्घ्यं समर्प्याहं स्तवमेतं पठेन्नरः पूर्णकृपा सदा तस्य भवति श्रेयसे शिवे नमः सोमाय शान्ताय नमः श्रीपतये विभो नमः पूर्णसुधांशाय नमो भक्तार्तिनाशिने पूर्णिमायां निशासन्ध्यां दीपवद्योतितं मनः यस्य नाम स्मृतेनैव भवत्यार्तिः क्षणादपि पूर्णिमा पर्वकाले च स्तोत्रं यः श्रद्धया पठेत् निरामयो निधिप्राप्तिः शान्तिः सन्ततिरप्यथा शशिनं च शिवं लक्ष्मीं एकभावेन यो भजेत् तस्य दुर्भाग्यमुत्सार्य सौख्यमायुः प्रजायते कलेशकान्तारसंहारं जीवनोत्सववर्धनं स्तोत्रं चिदानन्दमयं पठेत् त्रैलोक्यसाक्षिकं चन्द्रकलाधरं नाथं श्रीपतिं शिवरूपिणं नमामि पूर्णिमारात्रौ सौभाग्याय निरन्तरं जप्यं गायत्रीवद्भक्त्या स्तोत्रं चन्द्रोदयप्रभं श्रवणं दर्शनं चैव पूतं कुर्यात् कलौ युगे स्तोत्रं पूर्णशिवालक्ष्मी चन्द्ररूपं महामयं
पठन् पूर्णफलं प्राप्य भवसिन्धोः परं गतः। श्रीग्रहयामले तन्त्रे पूर्णिमा महाशक्तिस्तोत्रम् श्रीपूर्णिमा महाशक्तिदेव्यार्पणमस्तु।